नमामि श्री वेंकटेशं सर्वानिष्टनिवारकं सर्वाभीष्टप्रदं श्रीशं रामार्याभीष्टदैवतम् यत्कृपाकारुण्यबलात् श्रीमध्वशास्त्रं भाति मया अस्तु एषा भक्तियुक्ता रामाचार्यगुरुपादयोः सेवा। नमो भगवते तस्मै सर्वतः परमायते सर्वप्राणिहृदिस्थाय वामनाय नमो नमः। पूर्वतन उपन्यासे मुक्तनियामक भगवन्तस्य मुख्यप्राणनियामकत्वमाहात्म्यं ज्ञातवन्तः स्म। अथ द्वितीयाध्यायस्य द्वितीयावल्यां षष्ठः मन्त्रः। अत्र जीवेश्वरभेदज्ञापयितुं जीवभेदकभगवत्महिमानं प्रतिपादयति वेदपुरुषः। अयं मन्त्रः 31 अक्षराण्योपेत निश्चित अनुष्टुपछन्दोबद्धः। श्रुतिमन्त्रः अस्ति हन्तत इदं प्रवक्ष्यामि गुह्यं ब्रह्म सनातनं यथा मरणं प्राप्य आत्मा भवति गौतम। पुनरपि भगवत्स्वरूपं वक्ष्यामि इति यमः प्रतिजानीते हन्तत इति। हन्तत इति प्रतिज्ञावाक्यद्वयं स्वप्नान्तम् इति द्वितीयाध्यायस्य प्रथमावल्यां चतुर्थः मन्त्रात् प्राग् एव आकृष्य व्याख्यातम्। अतः अत्र मन्त्रस्य केवलमूलार्थं विशदयामः। हन्तत इदं प्रवक्ष्यामि गुह्यं ब्रह्म सनातनम्। हन्त इति आस्वादने। हन्त गौतम, हन्त एहे गौतम, त इदं गुह्यं सनातनम्। अहं ते तुभ्यम् इदं गुह्यं गोप्यं सनातनं ब्रह्म प्रवक्ष्यामि। कथं? यथा मरणं प्राप्य आत्मा भवति गौतम। आत्मा परमात्मा म्रियत इति मरणं म्रियमाणं जीवं प्राप्य यथा आत्मा नियामको भवति तथा प्रवक्ष्यामि। यद्वा इतरेण तु जीवन्ति इत्यत्र ब्रह्मणः सर्वजीवेभ्यो भेदः उक्तः। तमेव जीवेश्वरभेदं ज्ञापयितुं तत् उभयस्वरूपं वक्ष्यामि इति यमः प्रतिजानीते हन्तत इति। अहं ते तुभ्यम् इदं गुह्यं सनातनं ब्रह्म प्रवक्ष्यामि। हन्तत इदं प्रवक्ष्यामि गुह्यं ब्रह्म सनातनम्। यथा आत्मा मरणं प्राप्य यथा भवति, आत्मा जीवो मरणं प्राप्य यथा भवति तच्च प्रवक्ष्यामि। जीव ब्रह्मणोः भेद ज्ञापनाय इत्यर्थः। हन्तत इदं प्रवक्ष्यामि गुह्यं ब्रह्म सनातनं यथा मरणं प्राप्य आत्मा भवति गौतम। अथ
द्वितीयाध्यायस्य द्वितीयावल्यां सप्तमः मन्त्रः। अयं मन्त्रः 32 अक्षराण्योपेत अनुष्टुपछन्दोबद्धः। अत्र यत्पूर्वं प्रतिजातं भगवत्स्वरूपं विशदयति वेदपुरुषः। योनिमन्ये प्रपद्यन्ते शरीरत्वाय देहिनः सानुमन्येऽनुसंयन्ति यथा कर्म यथा श्रुतम्। आत्मा मरणं प्राप्य यथा भवति इति प्रतिज्ञातम् आह। योनिमन्ये प्रपद्यन्ते शरीरत्वाय देहिनः। अन्ये देहिनः अन्ये केचित् देहिनो मृताः सन्तः शरीरत्वाय शरीरवत्वाय मनुष्यादि योनिं प्रपद्यन्ते प्राप्नुवन्ति। तत् नियामकतया भगवान् अपि योनिं प्रपद्यत आप्राप्नोति इति भावः। योनिमन्ये प्रपद्यन्ते शरीरत्वाय देहिनः स्थाणुमन्येऽनुसंयन्ति। अन्ये केचित् देहिनः स्थाणुं स्थावरदेहम् अनुसंयन्ति संयन्ति। तत् नियामकतया भगवान् अपि इत्यर्थः। स्थाणुमन्येऽनुसंयन्ति। केषाचित् योनिप्राप्तिः केषाचित् स्थाणुं प्राप्तः इति कुतः इत्यत आह यथा कर्म यथा श्रुतम्। तत्तत् ज्ञानकर्मानुसारेण तत्प्राप्तिः इति भावः। तत्र यः कर्मफलभोक्ता स जीवः। यद्यपि जीवनियामकतया योन्यादिगमनमपि प्राप्नोत्येव ब्रह्म, तथापि न स्वकर्मार्जितशरीरप्राप्त्यर्थम्। अत एव श्रुतौ शरीरत्वाय इत्युक्तम्। अतः तयोः भेदः इति भावः। योनिमन्ये प्रपद्यन्ते शरीरत्वाय देहिनः स्थाणुमन्येऽनुसंयन्ति यथा कर्म यथा श्रुतम्। अथ द्वितीयाध्यायस्य द्वितीयावल्याम् अष्टमः मन्त्रः। अयं मन्त्रः जीवभेदकगुणयुक्त जीवनियामक भगवतः शोकमरणादिकं न स्यात् इति स्पष्टरूपेण प्रतिपादयति। अयं मन्त्रः गद्यवाची, अतो न छन्दोन्वेषणं वर्तते। श्रुतिमन्त्रः अस्ति य एष सुप्तेषु जागर्ति कामं कामं पुरुषो निर्ममाणः तदेव शुक्रं तद्ब्रह्म तदेव अमृतमुच्यते। तस्मिन् लोकाः शिताः सर्वे तदुनात्येति कश्चन एतद्वै तत्। म्रियमाण जीवनियामकस्य शोकमरणादिकं न शङ्कनीयम् इति भावेन तस्य व्यापारान्तरम् आह। य एष सुप्तेषु कामं कामं पुरुषो निर्ममाणः जागर्ति। यः
एष पुरुषः भगवान् सुप्तेषु जीवेषु लयादौ सत्सु कामं कामं स्वेच्छानुसारेण इति वा काम्यमानं स्वाप्नपदार्थजातम् इति वा अर्थः निर्ममाणः उत्पादयत् जागर्ति। तदाह तृतीयाध्याये द्वितीयपादे द्वितीयसूत्रे ओम निर्मातारं चैके पुत्रादयश्च ओम इति। तदेव शुक्रं तद्ब्रह्म तदेव अमृतमुच्यते। तदेव इति विधेयापेक्षा नपुंसकत्वं। शुक्रं शोकरहितं न तु अन्यत्। तदेव ब्रह्म पूर्वगुणं तदेव अमृतम् अनश्वरं नित्यमुक्तम् उच्यते श्रुत्यादौ वेदादिषु प्राज्ञैः इति वा। तदेव शुक्रं तद्ब्रह्म तदेव अमृतमुच्यते। किंच तस्मिन् लोकाः श्रिताः सर्वे तदुनात्येति कश्चन। तस्मिन् लोकाः सर्वे लोकाः श्रिताः आश्रिताः तद्ब्रह्म कोऽपि न अत्येति। एतत् वै तत् त्वया पृष्टम् एतत् य एष इत्यादिना उक्तगुणकं वै। अत्र इदम् उक्तं भवति अनेन सुप्तिमान् जीवः यः तेषु सुप्तेषु जागर्ति स विष्णुः इति तयोः भेदः स्पष्टम् उक्तम्। शुक्रं शोकरहितं शुक्रं तत् शोकराहित्यात् इति वचनात्। जीवस्तु शोकयुक्तः तदेव ब्रह्म पूर्णं न जीवः। तदेव नित्यमुक्तं जीवः तु न एवं विदः। तस्मिन् सर्वे लोका आश्रिताः न हि जीवे आश्रिताः। तदेव कोऽपि नात्येति जीवन्तु ब्रह्मैव अत्येति। अतः तयोः भेदः सिद्धः इति भावः। य एष सुप्तेषु जागर्ति कामं कामं पुरुषो निर्ममाणः तदेव शुक्रं तद्ब्रह्म तदेव अमृतमुच्यते। तस्मिन् लोकाः श्रिताः सर्वे तदुनात्येति कश्चन। एतत् वै तत्। इदानीम् अत्र एव विरमामि। उर्वरितविषयम् अग्रे अनुकरिष्यामः। श्रीकृष्णार्पणमस्तु।